நமஸ்தே நாராயணியம் தசகம் 37 ஸ்ரீ கிருஷ்ண அவதாரத்தினுள்ள காரணவும் ஒருக்கவும் சாந்திரந்தனோ ஹரே தைவாசுரே சங்கரே उत्कृत्ता अपि कर्म शेषवशतो ये तेन तेषाम् भूतलजन्मनां दिदिभुवाम् भारेण भूमिहि भूमिः देवैहि देवैः पुरैवागदैः हा दुर्जन भूरिभारमधिताम् पादो निधौ पादुकाम् एताम् पालय कन्द मे विवशताम् सम्पृच्छ देवानि मान् इत्यादि प्रजुरप्रलापविवशाम् आलोक्य ददामहीम् देवानाम् वदनानि वीक्ष्य परितो दद्यौ भवन्दम् हरे पूर्चे चाम्बुजभूरमू नैसुराः सत्यम् दरित्र्या वचः नन्नस्या भवतां चरक्षणविदौ दक्षो हि लक्ष्मीपदिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयो वारिधिम् नत्वा तम् स्तुमहे जययुः साखम् तवा केदनम् ते मुग्धानिलशालिदुग्धजलदेहे ीरङ्गदाः सङ्गदाः यावत्त्वत्पदचिन्तनै गमनसः तावत् सपादो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्ूचिवान् आख्यादः परमात्मना स्वयमहम् वाक्यम् तदा कर्ण्यदाम् जाने दीनदशामहम् दिविशदाम् भूमये च मीमेर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहम् समग्रात्मना देवा वृष्णिकुले भवन्धु कलया देवाङ्गनाच्छावनौ मल्सेवार्थम् इति त्वदीयवचनम् पादो जबूरुचिवान् श्रुत्वा कर्णरसायनम् तव वचः सर्वेषु निर्वापिद स्वान्देशी स गदेषु तृप्तान्मसु विख्यादे मधुरापुरे किल भवः सान्निध्य पुण्योत्तरे धन्याम् देवगनन्दनामुदवहत् राजा स सूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोदसम्मानयन् एदौ सुदतया गधपदिरदे अस्यास्त्वाम् अतिदुष्टमष्टमसुतो हन्देदि हन्देरिदः सन्द्रासात्सधु तन्वीं कृपाणीमदाद् गृह्णानच्चिकुरेषु ताङ्गलमदिः शौरेश्चिरम् सान्द्वनैः नो मुञ्झन् पुनरात्मजार्पणगिरा प्रीतो दयादो गृहान् आद्यम् तुल्सहजम् अपि स्नेहेन नाहन्नसौ दुष्टानाम् पपिदेवपुष्टकरुणा दृष्टा हि धीरेखता तावत् त्वम् मनसैव नारदमुनिः प्रोचेश भोजेश्वरम् यूयम् नन्वसुरा सुरा, सुरा च यदवो जानासि न प्रभो मायावी सहरिर्भवद्वदकृते भावी सुर प्रार्थनाद् इत्याकर्ण्य यदूनदू दुनदसौ शौरेच्छ सूनूनहन् प्राप्ते सप्तमगर्भतामहिपदौ त्वत्प्रेरणान् नीदे त्वमविभोः सच्चित्सुगैकात्मकः देवख्या जडरं विवेशिदविभो संस्तूयमानः सुरैः स त्वं कृष्णविधूयरोगपडलीं भक्तिं परां देहि मे नारायणा अखिल गुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायणा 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 गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द